सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ध्यानं करुणां तरङ्गिताक्षं कृतपाशाङ्कुशपुष्पबाणचापाम् अनिमाधिविरावृतं मयूकैः भाविच्चेमि भावयेत् भवानीं ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायदाक्षीं हेमाम्बां वीतवस्त्रां करिवलसत्ने पद्मावराङ्गीं सर्वालङ्कारयुक्तां सकर्मभैरां भक्तमित्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरदां सकलसम्पत्प्रदात्रीं महाकाली महालक्ष्मी महासरस्वती देवतायै नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि नवरत्नखचिता हेमसंहासनं समर्पयामि पादयोः पुष्पपुष्पनिर्जलं नमोमालिन पादयोः राज्यं समर्पयामि बलिहस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि भुजारकस्थानम् आपोष्टामयो भवस्थानं रुद्रेन्द्रधातः महेरणायुक्षसेयोवसूतमोरुषः तस्य पार्वतीनः वसुतीर्भमात्रः तस्मारङ्गमामवः सक्षया विजन्मदः ओमापो जनय धातनः श्रीमहाकाली